श्रीलक्ष्मी अष्टोत्तर शतनाम स्तोत्रम्। ॐ देवी उवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। अष्टोत्तरशतं लक्ष्म्याः श्रोतुमिच्छामि तत्त्वतः। श्रीश्वर उवाच देवी सा तु महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणात् भुक्तिमुक्तितं सर्वदारिद्र्यशमनं श्रवणात् भुक्तिमुक्तितं राजवश्यकरं दिव्यं गुह्यात् गुह्यतमं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वरान्दानां नितीनां नित्यदायकं समस्तदेव संसेव्यम् अणिमादि अष्टसिद्धितं किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकं तव प्रीत्याद्य वक्ष्यामि समाहितमनाः शृणु। अष्टोत्तरशतस्य महालक्ष्मीस्तु देवता अष्टोत्तरशतस्य महालक्ष्मीस्तु देवता। क्लीं बीजं पदमित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासकरन्यासः स इत्यादि प्रकीर्तितः अङ्गन्यासः करन्यासः स इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यतां भाग्यतां हस्ताभ्यामभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टबलप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजसङ्गपद्म निधिभिर्हि युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलधरां शुककन्दमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूधिकरि प्रसीद मह्यं त्रिभुवनभूधिकरि प्रसीद मह्यम्। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विबुधिं सुरभिं नमामि परमात्मिकां। वासं पद्मालयां पद्मां शुचिं स्वाहां स्वदां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं सदितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां कामां क्षीरोदसम्भवाम् अनुग्रहप्रदां बुद्धिं अनगां हरिवल्लभाम् अशोकाम् अमृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यकान्तां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां
चन्द्ररूपाम् इन्दिराम् इन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं दुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करणीं शान्तां शुक्लमाल्यां परां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धराम् उदाराङ्गां हरिणीं हेममालिनीं धनधान्यगरीं सिद्धिं श्रैणसौम्यां स्वप्रतां धनधान्यगरीं सिद्धिं स्त्रैणसौम्यां स्वप्रतां निर्भवेश्मगदानन्दां वरलक्ष्मीं वसुप्रतां शुभां हिरण्यप्राकारां समुद्रधनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकाळीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजधनयां श्रीरङ्गदां दामेश्वरीं दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्नन्दगडाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मादर्नमामि कमले कमलाय दाक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मीं प्रसीदत सततं नमतां चरण्ये लक्ष्मीं प्रसीद सततं नमतां चरण्ये। त्रिकालं यो जपेत् विद्वान् षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोति यत्नतः देवी नाम सहस्रेषु पुण्यम् अष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भृगुवारे शतं धीमान् पठेद्वस्त्रमात्रकम् अष्टैश्वर्यम् अवाप्नोति कुबेर इव भूतले दारिद्र्यमोचनं नाम सहस्रम् अम्बापरं शतं येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः भुक्त्वा विपुलान् भोगान् अस्या सायुज्यमाप्नुयात् प्रातःकाले पठेत् नित्यं सर्वदुःखोपशान्तये पडंस्तु चिन्तयेत् देवीं सर्वाभरणभूषितां पडंस्तु चिन्तयेत् देवीं सर्वाभरणभूषितां। श्रीलक्ष्मी अष्टोत्तर 100 नामस्तोत्रं सम्पूर्णम्।